दशमस्कन्धः अथैकोनत्रिंशोऽध्यायः 29th chapter from sloka 42. Sri Shuka Uvacha Iti Viklavitam Tasam Sritva Yogeshwareshwarah Rahasya Sadayam Gopi Atma Ramopyariramat Sri Shuka Uvacha Iti Viklavitam Dasam Shrutva Yogeshwareshwarah Rahasya Sadayam Gopi Atma Ramopyariramat Abhisametabhirudaracishtitah Yekshanot Pullamukhi Virachyutah Udaraha Sadvijakundadijitihi Yarochatainakaivodubhirvritah Vagiyamana Udgayanna Vanita Shatayutapah Ala Bibhrad Vaijayantim Yacharan Mandayan Vanam Nadhya Pulinamavishya Gopi Bihi Himavalukam Eme Tattaralananda Muda Bodavayuna Bahuprasara Parirambhakarala Koruni Vesanalabana Naima Nakhagrapataihi Shreyavaloka Hasite Vrajasundarinam
स्तम्भयन् रतिपतिं रमयाञ्चकार भयं प्रतिपतिं रमयाञ्चकार उत्तम्भयं प्रतिपतिं रमयाञ्चकार बाहुप्रसारपरिरम्भकरालकोरुणीभिस्तनालभरकर्मठकार्यवादैः श्रेयावलोकहरिते व्रजसुन्दरीणाम् उत्तम्भयं प्रतिपतिं रमयाञ्चकार एवं भगवतः कृष्णात् एवं भगवतः कृष्णा कृष्णात् कृष्णात् लब्धमाना महात्मनः लब्धमाना महात्मनः आत्मानं मे निरे स्त्रीणाम् आत्मानं मे निरे स्त्रीणाम् मानिन्योऽभ्यधिकं भुवि मानिन्योऽभ्यसिकं भुवि एवं भगवतः कृष्णात् लब्धमाना महात्मनः आत्मानं मे निरे स्त्रीणाम् मानिन्योऽभ्यसिकं भुवि तासां तत्सौभगमदम् तासां तत्सो भगवदम् वीक्ष्यमानं च केशवः वीक्ष्यमानं च केशवः प्रशमाय प्रसादाय प्रशमाय तत्रैव अन्तरधीयत तत्रैव अन्तरधीयत तासां तत्सो भगवदम् वीक्ष्यमानं च केशवः प्रशमाय प्रसादाय तत्रैव अन्तरधीयत श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवतो रासक्रीडा वर्णनं नाम एकोनत्रिंशोऽध्यायः एकोनविंशोऽध्यायः श्रीमद्भागवते महापुराणे